नमो नमः। अष्टमी कक्षा दशमः पाठः आत्मनेपदीया कंठस्थीकरणार्थम्। अपूर्वः कोऽपि कोशोऽयं विद्यते तव भारती, व्ययतो वृद्धिमायाति क्षयमायाति सञ्चयात्। कुसुमं वर्णसम्पन्नं गन्धहीनं न शोभते क्रियाहीनं मधुरं वचनं तथा। अपारे काव्यसंसारे कविरेकः प्रजापति, यथास्मे रोचते विश्वं तथा वै परिवर्तते। शतेषु जायते शूरः सहस्रेषु च पण्डितः, वक्ता दशसहस्रेषु दाता भवति वानवा। न देवो वर्तते काष्ठे न पाषाणे न मृण्मये, भावे हि विद्यते देवः तस्माद् भावो हि कारणम्। धन्यवादः।